श्रीगुरुभ्यो नमः। ॐ नमो नारायणाय नारायणीयम् अथ 53तमं दशकम्। अतीत्य बाल्यं जगतां प्रति त्वं विपेत्य गौगण्धवयोमनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तथा गो गणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव तीर्णः तदेव देवारभथास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनात्मस्त्वमुखस्य वाचां मोदादगाधेनुककाननं त्वम् तालतालीमिव हेत्वदुक्त्या बलेन धूतेऽथ भवेन धूर्भ्याम् मृदुः कुलश्चाभ्यपतत्पुरस्तात् फलोत्करोदेनुकदानवोऽपि समुद्यतो दैनुकपालनेऽहं कथं वदन् दैनुकमध्यकुर्वे इतीव मत्वा ध्रुवमग्रजीनासुरौभयोद्धारमजी घनस्त्वम् तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्तः तलेषु खेलन् भगवन्निरास्तः विनिघ्नते त्वय्यथ जम्बुकौघं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयम् श्रुतिप्रसिद्धं व्यधितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैनुतस्त्वम् सत्यं फलं जातमितीति साहि बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवस्रन्ति बृहन्ति तानि फलानि मेधो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैः भवनं पलौघं वहद्भिरागाः खलु बालकैस्त्वम् हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुरानि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। इति श्रीमन्नारायणीये धेनुकासुरवधन्नाम 53तमं दशकं समाप्तं। नारायणखिलगुरो भगवन्नमस्ते। गुरुभ्यो नमः।